श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षोडशः सर्गः। वसतस्तस्य तु सुखं राघवस्य महात्मनः शरद्व्यपाये हेमन्तऋतुरिष्टः प्रवर्तते। स कदाचित् प्रभातायां शर्वर्यां रघुनन्दनः प्रययावभिषेकार्थं रम्यां गोदावरीं नदीम्। प्रह्वः कलशहस्तस्तं सीतया सह वीर्यवान् पृष्ठतोऽनुव्रजन् भ्राता सौमित्रिरिदमब्रवीत्। अयं सकालः सम्प्राप्तः प्रियो यस्ते प्रियं वद अलङ्कृत इवा भाति येन संवत्सरः शुभः। नीहारपरुषो लोकः पृथिवी सस्यशालिनी जलान्यनुपभोग्यानि सुभगो हव्यवाहनः। नवाग्रयणपूजाभिः अभ्यर्च्य पितृदेवताः कृताग्रयणकाः काले सन्तो विगतकल्मषाः। प्राज्यकामा जनपदाः सम्पन्नतरगोरसाः विचरन्ति महीपालाः यात्रास्था विजिगीषवः। सेवमाने दृढं सूर्ये दिशमन्तकसेविताम् विहीनतिलकेन स्त्रीनोत्तरादिक्प्रकाशते। प्रकृत्या हिमकोशाढ्यः दूरसूर्यश्च साम्प्रतं यथार्थनामासु व्यक्तं हिमवान् हिमवान् गिरिः। अत्यन्तसुखसञ्चाराः मध्याह्ने स्पर्शतः सुखाः दिवसाः सुभगादित्याः छायासलिलदुर्भगाः। मृदुसूर्याः सनिहाराः पटुसीताः समारुताः शून्यारण्या हिमध्वस्ताः दिवसा भान्ति साम्प्रतम्। निवृत्ताकाशशयनाः पुष्यनीता हिमारुणाः सीतावृद्धतरायामाः त्रियामायान्ति साम्प्रतम्। रविसङ्क्रान्तसौभाग्यः तुषारारुणमण्डलः निःश्वासान्ध इवादर्शः चन्द्रमा न प्रकाशते। ज्योत्स्नी तुषारमलिना पौर्णमास्यां न राजते सीतेव चातपस्यामा लक्ष्यते न तु शोभते। प्रकृत्या शीतलस्पर्शः हिमविद्धश्च साम्प्रतं प्रवाति पश्चिमो वायुः काले द्विगुणशीतलः। बाष्पच्छन्नान्यरण्यानि यवगोधूमवन्ति च शोभन्तेऽभ्युदिते सूर्ये नदद्भिः क्रौञ्चसारसैः। खर्जूरपुष्पाकृतिभिः शिरोभिः
पूर्णतण्डुलैः शोभन्ते किञ्चिदानम्राः शालयः कनकप्रभाः मयूखैरुपसर्पद्भिः हिमनीहारसंवृतैः दूरमभ्युदितः सूर्यः शशाङ्क इव लक्ष्यते अग्राह्यवीर्यः पूर्वाह्ने मध्याह्ने स्पर्शतः सुखः संरक्तः किञ्चिदापाण्डुः आतपः शोभते क्षितौ अवस्यायनिपातेन किञ्चित् प्रक्लिन्नशाद्वला वनानां शोभते भूमिः निविष्टतरुणातपा स्पृशंस्तु विमलं शीतम् उदकं द्विरदः सुखम् अत्यन्ततृषितो वन्यः प्रतिसंहरते करम् एते हि समुपासीनाः विहगा जलचारिणः न विगाहन्ति सलिलम् अप्रगल्भा इवाहवम् अवस्यायतमो नद्धाः नीहारतमसावृताः प्रसुप्ता इव लक्ष्यन्ते विपुष्पा वनराजयः बाष्पसञ्छन्नसलिलाः ऋतविघ्नेयसारसाः हिमार्द्रवालुकैस्तीरैः सरितो भान्ति साम्प्रतम् तुषारपतनाच्चैव मृदुत्वात् भास्करस्य च शैत्यादगाग्रस्थमपि प्रायेण रसवज्जलम् जराजज्जरितैः पद्मैः शीर्णकेसरकर्णिकैः नाळशेषैः हिमध्वस्तैः न भान्ति कमलाकराः अस्मिंस्तु पुरुषव्याघ्रः काले दुःखसमन्वितः तपश्चरति धर्मात्मा त्वद्भक्त्या भरतः पुरे त्यक्त्वा राज्यञ्च मानञ्च भोगांश्च विविधान् बहून् तपस्वी नियताहारः सेते सीते महीतले सोऽपि वेलामिमां नूनम् अभिषेकार्थमुद्यतः वृतः प्रकृतिभिर्नित्यम् प्रयाति सरयूं नदीम् अत्यन्तसुखसंवृद्धः सुकुमारः सुखोचितः कथम् अपररात्रेषु सरयूमवगाहते पद्मपत्रेक्षणो वीरः श्यामो निरुदरो महान् धर्मज्ञः सत्यवादी च ह्रीनिषेधो जितेन्द्रियः प्रियाभिभाषी मधुरः दीर्घबाहुररिन्दमः सन्त्यज्य विविधान् भोगान् आर्यं सर्वात्मनाश्रितः जितः स्वर्गस्तव भ्रात्रा भरतेन महात्मना वनस्थमपि तापस्ये यस्त्वामनुविधीयते न पित्र्यमनुवर्तन्ते मातृकं द्विपदा इति ख्यातो लोकप्रवादोऽयं भरतेनान्यथा कृतः
भर्ता दशरथो यस्याः साधुश्च भरतः सुतः कथं नु साम्बा कैकेयी तादृशी क्रूरशीलिनी। इत्येवं लक्ष्मणे वाक्यं स्नेहाद्ब्रुवति धार्मिके परिवादं जनन्यास्तम् असहन् राघवो ब्रवीत्। न तेऽम्बा मध्यमा तात गर्हितव्या कथञ्चन तामेवेक्ष्वाकुनाथस्य भरतस्य कथां कुरु। निश्चितापि हि मे बुद्धिः वनवासे दृढौ रता भरतस्नेहसन्तप्ता बालिशी क्रियते पुनः। संस्मराम्यस्य वाक्यानि प्रियाणि मधुराणि च हृद्यान्यमृतकल्पानि मनः प्रह्लादनानि च। कदान्वहं समेष्यामि भरतेन महात्मना शत्रुघ्नेन च वीरेण त्वया च रघुनन्दन। इत्येवं विलपंस्तत्र प्राप्य गोदावरीं नदीं चक्रेऽभिषेकं काकुत्स्थः सानुजहासः सीतया। तर्पयित्वाथ सलिलैः ते पितॄन् दैवतानि च स्तुवन्ति स्मोदितं सूर्यं देवताश्च समाहिताः। कृताभिषेकः सरराजरामः सीताद्वितीयः सह लक्ष्मणेन कृताभिषेको गिरिराजपुत्र्या रुद्रः सनन्दी भगवानिवेशः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 16 सर्गः।